वृत्तं समाप्तं। हा इदानीम् तावत् वृत्तं गतं। हरि ओम्, नमो नमः। प्रसारणे कापि समस्या आसीत् इति मन्ये, पुनः आरम्भं कुर्मः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मित्राणि, शुद्धिकौमुदी वर्गे एतदस्ति 43तमं सत्रम्। पूर्वतने सत्रे वयं पुस्तकस्य 49,100 पृष्ठं परिशीलयन्तः आस्म। तत्र प्रथमं वाक्यं परिशीलितं, रामः राक्षससंहाराय ब्रह्मास्त्रं त्यक्तवान् इति। त्यक्तवान् इति न वक्तव्यं, ब्रह्मास्त्रं प्रयुक्तवान् इत्येवं प्रयोगः करणीयः इति चिन्तितम्। ततः अग्रिमं वाक्यं परिशीलयामः। सः गोष्ठ्यां स्वस्य प्रबन्धं मण्डितवान्। पुस्तके सस्य इत्यस्ति, मुद्रणदोषः। स्वस्य प्रबन्धं मण्डितवान्। एतेषु दिनेषु सर्वत्रापि गोष्ठ्यः भवन्ति, सेमिनार्स् भवन्ति, कार्यशालाः भवन्ति। तत्र सर्वत्रापि प्रबन्धवाचनं क्रियते, पेपर् प्रेजेण्टेशन् इति वदामः। तद् करणीयमेव, बहुत्र तद् क्रियते एव। तथा एतस्य वाक्यस्य प्रयोक्ता अपि कुत्रचित् गत्वा पेपर् प्रेजेण्टेशन् कृतवान् अस्ति। अनन्तरं सः वदन् अस्ति, तस्य विषये अन्यः वदति, सः गोष्ठ्यां स्वस्य प्रबन्धं मण्डितवान्। मण्डितवान् इति अस्थाने, उपस्थापितवान् इति प्रयोक्तव्यम्। मण्डितवान् इत्यत्र भूषणार्थकः मडि धातुः, मडि भूषणे इति धातुः अस्ति। अलङ्करणं मण्डनम् इति उच्यते। तथा हि कोशः मण्डनं स्यादलङ्कारे अलङ्करिष्णुनि वाच्यवत् इति। गोष्ठ्यां प्रबन्धस्य भूषणं नाम अलङ्करणं न क्रियते। प्रबन्धगतः विषयः श्राव्यते। अतः प्रबन्धः उपस्थाप्यते अथवा प्रबन्धः प्रस्तूयते अथवा प्रबन्धः वाच्यते, एवं प्रयोगः करणीयः। तस्मात् तदनुगुणः एव शब्दप्रयोगः वरम्। मातृभाषायाम् एतादृशप्रयोगाः क्रियन्ते। प्रबन्धमण्डनं करोति, सः प्रबन्धं मण्डयति, एवं प्रयोगः क्रियते मातृभाषायां। तस्य प्रभावकारणतः संस्कृतेनापि एवं वाक्यरचना कृता स्यात्। किन्तु परिहारः करणीयः, प्रबन्धम् उपस्थापयति इति प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, इतोपि किञ्चित् अन्नं नयतु भोः। कस्मिन् प्रसङ्गे एतत् वाक्यम् उच्यते इति अवगन्तव्यम्। कश्चित् अतिथिः मित्रं वा गृहं प्रति आगतवान् भवति, भोजनार्थम् उपविष्टम् अस्ति। सः किञ्चित् अन्नं स्वीकृतवान् अस्ति। तदनन्तरं सः अधिकं न स्वीकृतवान्, सङ्कोचं कृतवान् इति मन्ये। तस्मिन् समये एषः वदति, इतोपि किञ्चित् अन्नं नयतु भोः।
नयतुवोः इति वदन् अस्ति। कस्मिन् अर्थे इति चेत् अन्नम् इतोपि स्वीकरोतु इत्यर्थे। अन्नं स्वीकरोतु इति प्रयोगः शोभते, अन्नं नयतु इति प्रयोगः न शोभते। भोजनावसरे प्रयुक्तम् इदं वाक्यम्। परिवेष्टा भोक्तुः अन्नस्वीकारम् अभिलषति, स इतोपि अन्नं स्वीकरोतु इति। स्वीकारार्थे नयतेः प्रयोगं करोति सः, अन्नं नयतु भोः इति। किन्तु नयतिः न स्वीकारार्थकः। नयति इति क्रियापदं स्वीकारः इति अर्थं न ददाति। अतः स्वीकारार्थे तस्य प्रयोगः न युज्यते। एतस्यापि प्रयोगस्य कारणं प्रादेशिकभाषा प्रभावः एव। प्रायशः हिंदी भाषायाम् इतोपि किंचित् अन्नं, ले, लीजिए तथा किमपि प्रयोगः क्रियते इति मन्ये। तस्य प्रभावकारणतः नयतु इति प्रयोगः क्रियेत। अस्मिन् स्थाने इतोपि अन्नं स्वीकरोतु इति प्रयोगः उचितः। अनन्तरं वाक्यमस्ति, सः नगरे निवसन् कष्टेन भोजनादिव्ययं सम्पादयति स्म। कस्यचित् कथा उच्यते। सः ग्रामतः नगरं गतवान्, नगरे अत्यन्तं कष्टेन जीवनं करोति। अतः कष्टेन निवसन् सः भोजनादिव्ययं सम्पादयति इति वाक्यप्रयोगः कृतः अस्ति। भोजनादिव्ययं सम्पादयति इति प्रयोगः न युक्तः। सम्पादयति नाम अर्जयति इत्यर्थः। न कोऽपि व्ययम् अर्जयति। कोऽपि जनः गत्वा व्ययमेव अर्जयति किं? व्ययं न अर्जयति। व्ययाय धनं तु अर्जयितुम् अर्हति। व्ययं कर्तुं यद् धनम् अपेक्षितं तद् धनम् अर्जयितुम् अर्हति। सम्पादयतेः कर्म धनादिकं भवितुम् अर्हति। सम्पादयति, किं सम्पादयति? धनं सम्पादयति। तस्य कर्म धनादिकं भवितुम् अर्हति, न तु व्ययादिकं। व्ययः एव कर्म न भवति। अतः व्ययं सम्पादयति इति न वक्तव्यम्। अतः भोजनादिव्ययाय अथवा व्ययार्थं धनं सम्पादयति स्म। धनं सम्पाद्य भोजनादिव्ययं निर्वहति स्म। प्रथमं धनं सम्पादयति, तेन धनेन भोजनादिव्ययं निर्वहति स्म इति वा प्रयोक्तव्यम्। तदा एव अपेक्षितस्य अर्थस्य अभिव्यञ्जनं भवितुम् अर्हति। अतः पूर्वं यथा उक्तं, नगरे निवसन् कष्टेन भोजनादिव्ययं सम्पादयति इति न वक्तव्यम्। भोजनादिव्ययनिमित्तं धनं सम्पादयति इति वक्तुं शक्यते। अग्रिमं वाक्यं पृष्ठसङ्ख्या 60+100 पृष्ठम्। प्रथमं वाक्यमस्ति, भवता एतद्विषये चिन्ता विहितव्या नास्ति। चिन्ता विहितव्या नास्ति। विहितव्या इति अपशब्दः। तर्हि किं वक्तव्यं? विधातव्या इति प्रयोक्तव्यम्। तर्हि धातुः कः अत्र इति पृच्छ्यते चेत्
धा धातुः एव। दधातेः तादौ किति प्रत्यये परे एव हिः इति आदेशः दधातेः हिः इति सूत्रेण। पूर्वतनकक्षायाम् अस्माभिः परिशीलनं कृतमस्ति। क्तप्रत्ययः भवति चेत् विहितः इति रूपं भवति। क्तवतु प्रत्ययः भवति चेत् विहितवान् इति रूपं भवति। सर्वं चिन्तनं कृतमस्ति इदानीं। किन्तु अत्र तु तव्यत् प्रत्ययः अस्ति, विहितव्या इत्यत्र। तस्मात् हितादीनि रूपाणि सिद्धानि भवन्ति दधातेर्हिः इति सूत्रेण। हितादीनि रूपाणि नाम विहितं, विहितवान् इत्यादीनि तानि रूपाणि सिद्धानि भवन्ति। तव्यत् प्रत्ययः यद्यपि तादिः, तव्यत् आरम्भे तकारः अस्ति, अतः एषः प्रत्ययः तादिः अस्ति, तथापि कित् नास्ति। ककारः भवेत्, तस्य ककारस्य इत् भवेत्। यथा क्तप् प्रत्ययः अस्ति, आरम्भे ककारः अस्ति, तस्य इत् भवति। तस्मात् कारणात् क्तप् प्रत्ययः अस्ति चेत् हिः आदेशः भवति, विहितः इति रूपं भवति। क्तवतु प्रत्ययः अस्ति, तत्रापि क्तवतु आरम्भे ककारः अस्ति, ककारस्य इत् भवति। तस्मात् कारणात् दधातेर्हिः इत्यनेन हि आदेशः भवति। अतः विहितवान् इति रूपं भवति। किन्तु विधातव्यम् इत्यत्र तु धा धातुः, वि उपसर्गः, तव्यत् इति प्रत्ययः अस्ति, तव्यत् इति कित् नास्ति। तस्मात् कारणात् तव्यत् प्रत्ययः यद्यपि तादिः तथापि कित् न। यद्यपि आदौ तकारः अस्ति तथापि इत्संज्ञायुक्तः ककारः एतस्य नास्ति। तस्मात् हिः इत्यस्य प्रसक्तिः अत्र नास्ति। अतः विहितव्या इति रूपम् असाधु एव। साधुरूपं किमिति चेत् विधातव्या इत्येव। स्मरणीयं विहितं, विहितवान्, विधातव्या एवं भिन्नानि रूपाणि भवन्ति इति स्मरणीयम्। अग्रिमं वाक्यम् अस्ति। पतिः पत्नीं पृच्छन् अस्ति, पुत्रः निद्रां कृतवान् वा? आम्, निद्रां कृतवान् इति पत्नी वदति। निद्रां कृतवान् इति द्वयमपि योजयित्वा निद्रितवान् इति शब्दस्य प्रयोगं कृत्वा पतिः उक्तवान्, कदा निद्रितवान् इति। तदा पत्नी नाम बालस्य माता उत्तरं वदन्ती अस्ति, बालकः 10 वादने निद्रितवान्। 10 वादने बालकः निद्रितवान्। निद्रितवान् इति रूपम् असाधु। बहूनाम् आश्चर्यं भवेत्। वयं सामान्य संभाषणे सः निद्रितवान् अस्ति, सा निद्रितवती अस्ति इत्यादि रूपाणि वदामः एव। किन्तु निद्रितवान् इति अशुद्धं रूपम्। किं प्रयोक्तव्यं तर्हि? निद्राणवान्। स्त्री चेत् निद्राणवती इति प्रयोगः करणीयः। अथवा निद्रितः, बालिका चेत् निद्रिता इति प्रयोगः करणीयः। अथवा सुप्तः इति वरम्। स्वापं करोति चेदपि निद्रां करोति इत्येव अर्थः। अतः सः सुप्तवान्, सुप्तवती इति कथनं सुकरम्। निद्रितवान्, निद्रितवती इति न वक्तव्यम्। यदि
सः एव धातुः प्रयोक्तव्यः अस्ति, तर्हि निद्राणवान् निद्राणवती इति वक्तव्यम्। किमर्थम् इति चेत् नि इति उपसर्गः, नि इति उपसर्गात् द्रा धातोः, निद्रा इत्यत्र धातुः कः इति चेत् द्रा कुत्सायां गतौ इति कश्चन धातुः अस्ति, द्रा धातुः अस्ति। नि उपसर्गात् द्रा धातोः क्तवतु प्रत्यये सति संयोगादेः आतो धातोर्यण्वतः इति सूत्रेण क्तवतु प्रत्ययावयवस्य तकारस्य नाम निष्ठातकारस्य नकारः भवति, तकारस्य नकारादेशः भवति, ततः नकारस्य णत्वं भवति, ततः णत्वे सति निद्राणवान् इति रूपं भवति। निद्रितवान् इति रूपं तु न भवति क्तवतु प्रत्यये परे। अतः नि उपसर्गः द्रा धातुः क्तवतु प्रत्ययः चेत् निद्राणवान् इत्येव रूपम्। स्त्रीलिंगे निद्राणवती इत्येव रूपं, न तु निद्रितवान् निद्रितवती इति। तर्हि निद्रितः इति वक्तुं शक्यते इत्युक्तमस्ति। तद् कथम् इति चेत् निद्रितः इत्यत्र तारकादिभ्यः इतच्, सो निद्रा शब्दात् इतच् प्रत्ययः क्रियते। निद्रा अस्य संजाता इत्यर्थे इतच् प्रत्ययः क्रियते, तदा निद्रायुक्तः इति तात्पर्यं भवति। अतः निद्रितः इति रूपं योग्यम् इति साधयितुं शक्यते। किमर्थम् इति चेत् निद्रितः इति इतच् प्रत्ययान्तं रूपम्। निद्रितः इत्यत्र तारकादिभ्यः इतच्, निद्रायुक्तः इति तात्पर्यं भवति। निद्रितवान् इति प्रयोगः तु क्रियते भ्रान्त्या एव। सरलः मार्गः इत्युक्ते वयं विभज्य प्रयोगं कुर्मः। निद्रां कृतवान् निद्रां कृतवती। यदि द्राधातोरेव प्रयोगः करणीयः इति इच्छा अस्ति तर्हि निद्रितः निद्रिता इति वा वदेम। अग्रिमं वाक्यम्। अद्यत्वे अध्यापकाः परीक्षायाम् उत्तराणि लेखापयन्ति। बहवः छात्राः परीक्षायां किम् उत्तरं लेखनीयम् इति न जानन्ति। छात्राः अनुत्तीर्णाः भवन्ति चेत् शिक्षकाणां गौरवं न्यूनं भवति। तदर्थं केचन शिक्षकाः किं कुर्वन्ति इति चेत् उत्तराणि श्रावयित्वा छात्राः यथा लिखेयुः तथा केचन कुर्वन्ति। तादृशप्रसङ्गे इदं वाक्यम् उक्तमस्ति। अद्यत्वे अध्यापकाः परीक्षायाम् उत्तराणि लेखापयन्ति। लेखापयन्ति इति अपशब्दः, लेखापयति इति अपप्रयोगः। लेखयन्ति इति प्रयोक्तव्यं। लिखति लेखयति। शिक्षकाः उत्तराणि लेखयन्ति इति कथनं पर्याप्तम्। लिखधातोः निचि लेखयति इति रूपम्। निचि परे आत्वस्य अभावात् अर्तिह्री इति सूत्रेण न पुक् लेखापयति इत्यादिकं यद्वदन्ति भ्रान्त्या, पकारः कथम् आगच्छति इति चेत् पुक् आगमः अस्ति चेत्, पुक् आगच्छति चेत् लेखापयति इति रूपं भवति। किन्तु पुक् तत्र न याति, सूत्रेण पुक् न। अतः लेखापयति इति रूपं न भवति। यदि पुक् इष्यते
एव तर्हि न अहं पुगन्तं रूपमेव इच्छामि इति कश्चन यदि दृढम् आगृह्णाति तर्हि यदि पुक् इष्यते एव तर्हि लिखापयति इति रूपं कथञ्चित् समर्थनीयं। तदपि लेखापयति न, लिखापयति इति रूपं कथञ्चित् समर्थनीयं। गुणरहितं, गुणसहितं चेत् लेखापयति, गुणरहितं रूपं लिखापयति इति रूपं कथमपि साधयितुं शक्यते। मनोरमायाम् इत्थं समर्थ्यते। मनोरमायां मनोरमा व्याख्याने एवं समर्थनं कृतमस्ति। अयनम् आयः प्राप्तिः, प्रथमम् अयनम् अथवा आयः सः शब्दः साध्यते। अयनम् आयः प्राप्तिः, लिखस्य आयः लिखायः, तं करोति इति लिखापयति। लिखायः अस्ति, लिखायं करोति इति लिखापयति। स्थितस्य गतेः चिन्तनार्थम् अत्र अयं क्रमः आश्रितः दृश्यते। अतः तस्य परिहारः एव वरम्। लेखयति इत्येव प्रयोगः शोभते, क्लेशोऽपि नास्ति। अतः महता प्रयत्नेन लिखापयति इति प्रयोगकरणं नावश्यकमेव। इतोपि सरलः प्रयोगः लेखयति इति प्रयोगः, तथैव प्रयोगः कर्तुं शक्यते एव। अग्रिमं पृष्ठं प्रथमं वाक्यमस्ति। यद्यपि इतोपि बहु चर्चा करणीया अस्ति, एतं विषयं वयं श्वः चर्चिष्यामः। कञ्चित् कालं यावत् चर्चां कृत्वा अनन्तरं सर्वे वदन्ति एतं विषयं वयं श्वः चर्चिष्यामः। चर्चयिष्यामः इति प्रयोगः वरम्। चर्चिष्यामः न चर्चयिष्यामः इति प्रयोगः वरम्। अध्ययनार्थकः चर्च धातुः दशमगणीयः, दशमे गणे पठितः अस्ति सः धातुः। चर्चयति इति लटि प्रथमपुरुष एकवचनान्तं रूपम्। सः विषयं चर्चयति, सर्वे वयम् उपविश्य विषयं चर्चयामः, एवं रूपाणि। लृटि चर्चिष्यति इति रूपम्। धातुः अयं सेट् इति कारणतः नेः अनिटि इति सूत्रेण नेः लोपः न भवति। अतः चर्चयिष्यति चर्चयिष्यति इति रूपं सिद्धं भवति। न चर्चिष्यति इत्येव साधनीयम् इति विचारः क्रियते चेत् सर्वोऽपि चुरादि निच् पाक्षिकः। चुरादिगणे सर्वेषां निच् प्रत्ययः विकरणप्रत्ययः, किन्तु निच् पाक्षिकः इति एकः वादः अस्ति। सर्वोऽपि चुरादि निच् पाक्षिकः इति पक्षे तु चर्चति इति रूपं स्यात्। तस्य भविष्यति चर्चिष्यति इति रूपं भवेत्, किन्तु चर्च धातुः चुरादिः। चर्च धातुः चुरादिः निजन्तः एव प्रयुज्यते सर्वत्र। बादौ तुदादौ च स्थितयोः चर्च धात्वोः परिभाषणादयः अर्थाः। परिभाषणं नाम सनिन्दोपालम्भः, निन्दासहितम् उपालम्भनं, तर्जनम्, अधिक्षेपः। स च अत्र न अभिप्रेतः। तस्मात् तयोः प्रयोगः भवितुं
न अर्हति अत्र। अतः दशमगणे विद्यमानः धातुः एव स्वीकरणीयः भवति। तत्र निच् भवत्येव, तस्मात् कारणात् चर्चयिष्यति इत्येव लटि प्रथमपुरुष एकवचनम्। उत्तमपुरुष बहुवचनं वयम् एतं विषयं श्वः चर्चयिष्यामः इत्येव वक्तव्यं भवति। अग्रिमं वाक्यं, सः केनापि सह सम्भाषयितुं न इच्छति। सम्भाषयितुं न इच्छति। सम्भाषयितुम् इति प्रयोगः अस्थाने, सम्भाषितुम् इति प्रयोक्तव्यम्। पूर्वतनवाक्ये तत्र चर्चयिष्यामः, अत्र तु सम्भाषयितुम् इति न वक्तव्यं, सम्भाषितुम् इति वक्तव्यं। तत्र तु चर्चिष्यति इति न वक्तव्यं, चर्चयिष्यति इति यकारसहितं रूपं वक्तव्यम्। अत्र यकारसहितं रूपं सम्भाषयितुम् इति न वक्तव्यं, सम्भाषितुम् इति वक्तव्यम्। सम्भाषते इत्यस्य तुमुन्नन्तं रूपं सम्भाषितुं, भाषते भाषितुं। सम्भाषयतेः ण्यन्तस्य तुमुन्नन्तरूपं सम्भाषयितुं। सम्भाषते इत्यस्ति अणिजन्तं रूपं, सम्भाषयते अथवा सम्भाषयति इति निजन्तं रूपम् अस्ति। निजन्तं रूपं यदस्ति तस्य तुमुन् प्रत्यये कृते सति सम्भाषयितुम् इति भवितुम् अर्हति। प्रकृतवाक्ये सः स्वयं सम्भाषणं कर्तुम् इच्छति। सः केनापि सह सम्भाषणं कर्तुं न इच्छति स्वयम् इति वक्तव्यम्। अतः तु सम्भाषितुं न इच्छति इत्येव वक्तव्यम्। अन्येन कारयितुं न इच्छति, अतः ण्यन्तस्य प्रयोगः न उचितः। सम्भाषितुम् इति अणिजन्तस्य रूपस्यैव प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, विना कारणं बालाः न ताडितव्याः। विना कारणं बालाः न ताडितव्याः। ताडितव्यः इति रूपम् असाधु। ताडयितव्यः इति प्रयोक्तव्यं। ताडयितव्यः इति। आघातार्थकः तडधातुः दशमगणीयः। वर्तमाने प्रथमैकवचने ताडयति इति रूपं। तस्य सेट्त्वात् तव्यति इडागमे गुणे अयादेशे ताडयितव्यम् इति रूपं भवति। ताडितव्यम् इति रूपं तु असाधु एव। अतः बालाः केनापि न ताडयितव्याः। ताडितव्याः न ताडयितव्याः। अग्रिमं वाक्यम्, अद्य सभायां पारितोषिकानि वितरितानि। एतस्य रूपस्य प्रयोगं तु बहवः कुर्वन्ति। बहूनां मुखात् श्रुतमस्ति मयापि। वस्तूनि वितरन्तु, अनन्तरं सर्वाणि वस्तूनि वितरितानि वा, पुस्तकानि वितरितानि वा इति वदामः। सभायां पारितोषिकानि वितरितानि। वितरितानि इति अपशब्दः। वितीर्णानि इति प्रयोक्तव्यं। वितीर्णानि न तु वितरितानि। वितीर्णानि इति वक्तव्यम्। तरणार्थकात् तृ धातोः सनि विकल्प इट्कत्वात् निष्ठायां नाम क्तप्रत्यये यस्य विभाषा इति
इटः निषेधः। इत्वे रपरत्वे दीर्घे रदाभ्यां निष्ठातो नः इति सूत्रेण निष्ठातकारस्य नकारः। महती प्रक्रिया भवति, तद्विषये बहु चिन्तनं वयं न करिष्यामः। रसाभ्यां नोणः समानपदे इति सूत्रेण नकारस्य णकारः। तस्मात् तीर्णः इति रूपम्, वितीर्णः, वितीर्णम् इति रूपम्। क्तप्रत्यये इट् तो नास्ति, अतः तरितम् इति रूपम् असाधु। अतः किमपि पुस्तकं वितरितुम् अथवा वितरितम् इति न वक्तव्यम्। तुमुन् प्रत्यय विषये वयं पूर्वं चिन्तनं कृतवन्तः। तर्तुम् इति न भवति, तरितुं तरीतुम् इति एकं चिन्तनं कृतवन्तः। इदानीं क्तप्रत्यये सति वितरितुम् इति न भवति, वितीर्णम् इति वक्तव्यम्। अतः तरितम् इति रूपम् असाधु। अतः सभायां पारितोषिकानि वितीर्णानि इति प्रयोगः करणीयः। अत्रापि सरलः मार्गः इत्युक्ते सर्वेषां वितरणं कृतम् इति वक्तुं शक्यते एव। अग्रिमं पृष्ठं, साक्षात् मातृभाषायाः अनुवादं वयं कुर्मः, तेन कारणेन केचन दोषाः सम्भवन्ति। तादृशानि कानिचित् उदाहरणवाक्यानि अत्र सन्ति। व्याघ्राय वृक्षारोहणं न आगच्छति। वृक्षारोहणं न आगच्छति, तदपि व्याघ्राय, व्याघ्राय वृक्षारोहणं न आगच्छति। मम संस्कृतं न आगच्छति। यदा उत्तरभारतीयाः मिलन्ति, पृच्छन्ति हिंदी भाषां जानाति वा इति, वयं वदामः अहं मम हिंदी नागच्छति, हिंदी भाषा नागच्छति। एवमेव मम संस्कृतं न आगच्छति। भवते संस्कृतम् आगच्छति किम् इति प्रश्नं कुर्मः। एतेषु वाक्येषु ज्ञानार्थे गम् धातुः प्रयुक्तः अस्ति। व्याघ्राय वृक्षारोहणं न आगच्छति, ज्ञानम् इत्यर्थे आगच्छति गम् धातोः प्रयोगः कृतः अस्ति। एतादृशः प्रयोगः शिष्टैः क्वापि न कृतः। प्रादेशिकभाषायाः साक्षात् अनुवादः एषः, शब्दशः अनुवादः। अतः एतादृशाः प्रयोगाः सर्वदा परिहरणीयाः। व्याघ्रः वृक्षम् आरोढुं न शक्नोति, अथवा व्याघ्रः वृक्षम् आरोढुं न जानाति। ज्ञानार्थः यदि स्वीक्रियते न जानाति इत्यपि वक्तुं शक्यते, अथवा आरोढुं सः न शक्नोति इति वक्तुं शक्यते। मम संस्कृतं न आगच्छति इति न, मया संस्कृतं न ज्ञायते इति वा, अहं संस्कृतं न जानामि इति वा वक्तुं शक्नुमः। भवते संस्कृतम् आगच्छति किम् इति प्रश्नः न करणीयः। भवान् संस्कृतं जानाति किम्, अथवा भवता संस्कृतं ज्ञायते किम्, कर्मणि प्रयोगः, तथा वा प्रयोगः करणीयः। इत्येवमादिरूपेण वाक्यविन्यासः करणीयः। बहूनां मुखात् एषः प्रयोगः श्रुतः अस्ति। तत्र कारणं तु मातृभाषायाः प्रभावः एव। अग्रिमं वाक्यमस्ति, यदि अहं रात्रौ गृहं न गच्छेयं तर्हि गृहजनाः चिन्तिताः भवन्ति, चिन्ताग्रस्ताः भवन्ति इति प्रयोक्तव्यम्। किमर्थम् इति चेत् संज्ञानार्थकस्य चिति धातोः
लटि प्रथमैकवचने चिन्तयति इति रूपम् स च सकर्मकः सकर्मकधातुभ्यः गत्यर्थकभिन्नेभ्यः क्तप्रत्ययः कर्मार्थे एव चिन्तितः इत्यस्ति किल क्तप्रत्ययः अस्ति अत्र कर्तृर्थे प्रयोगः कृतः अस्ति किन्तु तेभ्यः सर्वेभ्यः कर्मार्थे क्तप्रत्ययः विहितः अस्ति अतः चिन्तितः इत्यस्य कर्तृपदं तृतीयान्तं भवेत् प्रकृतवाक्ये गृहजनाः इति प्रथमान्तं पदम् अस्ति अतः वाक्यस्य अयुक्तता यदि अहं रात्रौ गृहं न गच्छेयं तर्हि गृहजनाः चिन्तिताः भवन्ति इति न वक्तव्यम् तर्हि किं वक्तव्यं चिन्ताग्रस्ताः भवन्ति चिन्तायुक्ताः भवन्ति इति वा वक्तव्यम् गृहजनैः इति प्रयोगादपि न इष्टसिद्धिः इति तो विषयान्तरं तत् तृतीयाविभक्तिः प्रयोक्तव्या इत्युक्तं तर्हि गृहजनैः इति वदामि यदि अहं रात्रौ गृहं न गच्छेयं तर्हि गृहजनैः चिन्तिताः भवन्ति न तथापि न वक्तव्यं तेनापि इष्टसिद्धिः न भवति गृहजनैः इति प्रयोगादपि न इष्टसिद्धिः इति तो विषयान्तरम् एतत् अन्यच्च चिन्तयतेः न प्रसक्तिः अत्र चिन्ताग्रस्तता वक्तुम् इष्टा ते चिन्ताग्रस्ताः भवन्ति चिन्ताग्रस्तत्वं वक्तुम् इष्टमस्ति अतः चिन्ताग्रस्ताः चिन्तायुक्ताः चिन्ताकुलाः वा भवन्ति इति वाक्यविन्यासः एव शोभते नैव एतदपि साधयितुमेव इच्छामि इति अनुरोधं यदि करोति तर्हि तदर्थमपि मार्गान्तरम् अस्ति चिन्ता अस्य अस्ति इति चिन्तितः इति इतच् प्रत्ययान्त कथनं तो अगतिकगत्या साधुत्वं साधनीयमेव इति निर्णयः क्रियते चेत् अगतिकगत्या साधयितुं शक्यते अग्रिमं वाक्यं तेन धनिकः संपृक्तः तेन धनिकः संपर्कितः द्वयोर्मध्ये कतरत् शुद्धम् इति प्रश्नः भवति संस्कृतसप्ताहः अस्ति अस्मिन् अवसरे बहूनां सम्पर्कः करणीयः अनन्तरं पृच्छामः भवता कति जनाः संपृक्ताः भवत्या कति जनाः संपर्किताः इति प्रश्नं पृच्छामः संपृक्तः संपर्कितः संपृक्तः संपर्कितः इति रूपद्वयमपि साधु मया कश्चित् धनिकः संपृक्तः कश्चित् धनिकः संपर्कितः रूपद्वयमपि साधु पृची संपर्के धातुः पृची धातुः पृची संपर्के इत्येषः सेट्कः धातुः इट् सहितः सेट् धातुः अस्ति तथापि क्तप्रत्यये न इट् श्वीदितो निष्ठायाम् इति सूत्रेण इटः निषेधात् इट् न भवति इति निषेधः अस्ति क्तप्रत्ययः निष्ठा संज्ञायुक्तः चोः कुः इत्यनेन यकारस्य कुत्वं भवति चकारस्य कुत्वं भवति तस्मात् संपृक्तः इत्यस्य रूपस्य सिद्धिः भवति संपृक्तः इति रूपं कथं सिद्धं भवति इति प्रथमं दर्शितमस्ति अनन्तरं संपर्कितः इति रूपं तु संपर्कयति इति निजन्तं यद् रूपमस्ति तस्य क्तान्तं रूपम् संपर्क शब्दात्
तत्करोति तदा चष्टे इति सूत्रेण णिच् प्रत्ययः। तस्मात् संपर्कयति इति लडन्तं रूपं, संपर्कयति लडन्तं रूपं, तस्य क्तप्रत्यये कृते सति इति संपर्कितः इति रूपम्। एवं संपृक्तः इति रूपं पृची धातोः क्तप्रत्यये सिद्धं भवति। वस्तुतः लट् लकारे पृणक्ति इति रूपम् अस्ति। पृणक्ति, संपृणक्ति, तस्य क्तप्रत्यये सति संपृक्तः इति रूपं भवति। णिचि संपर्कयति इति भवति, तस्य क्तप्रत्यये कृते सति संपर्कितः इति रूपं भवति। तस्य क्तप्रत्यये कृते इति संपर्कितः इति रूपम्। एवं संपृक्तः इति रूपं पृची धातोः क्तप्रत्यये कृते सिद्धं भवति। संपृक्तः इति रूपम्। संपर्कितः इति रूपं तु संपर्कयति इत्यस्य नाम निजन्तस्य क्तप्रत्यये कृते सिद्धं रूपम्। अतः उभयतः अपि साधुता। अतः संपृक्तः इति वा उच्यतां, संपर्कितः इति वा उच्यतां, उभयतः अपि साधुत्वं वक्तुं शक्यते। नमो नमः। अग्रिमकक्षायां मिलामः।